కొత్తకోట మండలం కానాయపల్లి సుప్రసిద్ధమైన శైవక్షేత్రం శ్రీకోటిలింగేశ్వర దత్త దేవస్థానములో ఈరోజు సోమవారం ప్రభాత వేళ శ్రీకోటిలింగేశ్వర స్వామివారికి మరియు స్వర్ణ కవచ పంచలోహ శివలింగానికి భక్తిశ్రద్ధలతో పంచామృతాలతో మరియు భస్మగంధ కుంకుమ జలాలతో అభిషేకం జరిపి ధూపదీప నైవేద్యాలతో మహామంగళహారతి సమర్పించడం జరిగింది. नमो अस्तु नीलग्रीवाय सहस्राक्षाय नीलशयने भाभ्या नमो बाहुभ्यां तव धन्मने परिदे धन्मनो हिरस्मान् विश्वतो परिपूजः नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय क्षयमुखक्रान्तकालिकाग्निकालाय कालाग्निरुद्राय भावे मन्त्रबलिन्दरित्वन्नीललोहिता दुर्मैर्वाजे विरागतं वाजस्तमे प्रथमस्तमे प्रयतिस्तमे प्रतिस्तमे धीरिस्तमे एकदस्तमे ज्वरस्तमे लोकस्तमे श्रावस्तमे दृस्तमे ज्योतिस्तमे दिवस्तमे प्राणस्तमे पानः चमे व्यानस्तमे दुस्तमे चित्तञ्जमादितञ्जमे वाक्चमे मनस्तमे दक्षस्तमे सोतरञ्जमे दक्षस्तमे बलञ्जमोजस्तमे दहस्तमे आयुषमे जराचमे आत्माचमे धनुस्तमे जन्मस्तमे परमस्तमे कानचमे स्थानस्तमे परोगुंसमे शरीरांजमे येष्टंजस्तमे मधिस्तमे चञ्चमे मयस्तमे प्रियन्तमे यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वार्घ्यमे वन्दनां वृत्तोर्मुखी अमामृताः वस्त्रं परिकल्पयामि गन्धद्वारान्तरादर्शः नित्यपुष्टाङ्गरेशनेः ईश्वरीगुं सर्वभूतानः स्वामियोऽपि श्रियं श्रीगन्धां धारयामि कुङ्कुमं काञ्चनं दिव्यं कामिन्या कामसम्भवां कुङ्कुमेनाचितस्यम्भो अतस्य अञ्जीप्रयस्तमे अलङ्करणार्थमावरणार्थमरिद्राः कुङ्कुमचूर्णः समर्पयामि कुङ्कुमोदकेन स्नापयामि रवदर्शनं प्रयागे माधवन्दिष्टा एकबिल्वं शिवार्पणं मूलधा ब्रह्मरूपाय मध्यदा विष्णुरूपिणे अग्रशिवरूपायाम् एकबिल्वं शिवार्पणम् ॐ निधनपतये नमः ॐ निधनपदान्तिकाय नमः ॐ ऊर्ध्वाय नमः ॐ ऊर्ध्वलिङ्गाय नमः ॐ हिरण्याय नमः हिरण्यलिङ्गाय नमः ॐ सुवर्णाय नमः ॐ सुवर्णलिङ्गाय नमः ॐ दिव्याय नमः ॐ दिव्यलिङ्गाय नमः ॐ भवाय नमः ॐ भवलिङ्गाय नमः ॐ शर्वाय नमः ॐ शर्वलिङ्गाय नमः ॐ शिवाय नमः ॐ शिवलिङ्गाय नमः ओम कर्पूरगौरं करुणावतारं संसारसारं भुजगेन्द्रहारं सदा वदन्तं हृदयारविन्दे भावं भवानी सहितं नमामि हस्ते कोरङ्गं गिरिमध्यरङ्गं शृङ्गारिताङ्गं गिरिजानुसङ्गं मूर्ते शुभङ्गं मदनगोवङ्गं त्रिकोटिलिङ्गं शिरसा नमामि त्रिकोटिलिङ्गं शिरसा नमामि रजवात्र